श्री हनुमान रक्षा स्तोत्र। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे
भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं
वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं
शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कासमुदारभुजविक्रमं
मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दम् उददादित्यशङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलैमरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम्
उददवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे।